नमो नमः मित्राणि। संस्कृतभाषाशिक्षणे सर्वेषां हार्दं स्वागतम् अस्ति। संस्कृतभारत्या द्वारा संचालित सरल संस्कृत भाषाशिक्षणे पुनः एकवारम् अहं भवतां सर्वेषां स्वागतं करोमि। किञ्चित् वयम् अग्रे पठामः। बालकः। एषः कः? एषः बालक है। एषः बालक। यह कौन है? यह बालक है। एषः कः? एषः वैद्य। एषः कः? एषः अश्वः। एषः कः? एषः कन्दुकः। एषः कः? एषः स्यूतः। एषः कः? एषः चषकः। एषः कः? एषः वृक्षः। एषः कः? एषः चमसः। एषः कः? एषः कण्डोलः। एषः कः? एषः दीपः। मित्राणि, अत्र पश्यन्तु, ये शब्दाः सन्ति ते सर्वे शब्दाः पुल्लिङ्गाः सन्ति। सरलः अस्ति। यस्य अन्ते विसर्गः आगच्छति ते शब्दाः पुल्लिङ्गः शब्दाः भवन्ति इति भवन्तः अवगतवन्तः इति अहं चिन्तनं करोमि। वयं किञ्चित् अग्रे चलामः। पश्यन्तु मित्राणि, अत्र स्त्रीलिङ्गः शब्दः प्रारम्भः भवति। ध्यानं ददातु, ये सभी शब्द स्त्रीलिङ्ग में हैं। एषा का? एषा वेद्या। एषा का? एषा बालिका। एषा का? एषा उत्पीठिका। एषा का? एषा पेटिका। एषा का? एषा औकरिका। एषा का? एषा स्थालिका। एषा का? एषा शाटिका। एषा का? एषा छुरिका। एषा का? एषा नर्तकी। ऐसा का? ऐसा जननी। ऐसा का? ऐसा कुपी। ऐसा का? ऐसा घटी। ऐसा का? ऐसा दूरवाणी। ऐसा का? ऐसा द्रोणी। ऐसा का? ऐसा कर्तरी। मित्राणि, अत्र पश्यन्तु, ये शब्दाः सन्ति ते सर्वे शब्दाः स्त्रीलिङ्गाः शब्दाः सन्ति। यस्य अन्ते दीर्घ आ, दीर्घ इ, दीर्घ उ यस्य अन्ते भवन्ति ते शब्दाः सर्वे स्त्रीलिङ्गाः शब्दाः सन्ति। स्त्रीलिङ्गाः शब्दाः भवन्ति इति भवन्तः अवगतवन्तः इति अहं चिन्तनं करोमि। किञ्चित् वयम् अग्रे चलामः। मित्राणि, अत्र पश्यन्तु, अत्र नपुंसकलिङ्गः शब्दः अस्ति। छत्रम्। एतत् किम्? एतत् छत्रम्। एतत् किम्? एतत् क्रीडनकम्। एतत् किम्? एतत् मित्रम्। एतत् किम्? एतत् वस्त्रम्। एतत् किम्? एतत् सितकम्। मित्राणि, अत्र ध्यानं ददातु, पुल्लिङ्गे यदा भवति तदा एषः, स्त्रीलिङ्गे एषा, नपुंसकलिङ्गे एतत्। एतत् किम्? एतत् सितकम्। एतत् किम्? एतत् पुष्पम्। एतत् किम्? एतत् फलम्। एतत् किम्? एतत् पर्णम्। एतत् किम्? एतत् व्यञ्जनम्। एतत् किम्? एतत् वाहनम्। मित्राणि, अत्र पश्यन्तु भवन्तः, ये शब्दाः सन्ति ते सर्वे शब्दाः नपुंसकलिङ्गाः शब्दाः सन्ति। भवन्तः अवगतवन्तः इति अहं चिन्तनं करोमि। वयम् अग्रे चलामः। पुरुषः। एकवचने अस्ति पुरुषः। कः अस्ति? पुरुषः अस्ति। पुरुषाः सन्ति। पुरुषः अस्ति। यदि वयम् एकवचने वदामः, कः अस्ति? पुरुषः अस्ति। के सन्ति? पुरुषाः सन्ति। एकवचन के लिए पुरुष और बहुवचन के लिए पुरुषाः
पुरुषः विसर्ग अपि अस्ति, बहुवचने विसर्ग अपि अस्ति इति अस्माभिः ध्यानं दातव्यम्। सैनिकः, सैनिकाः। कः अस्ति? सैनिकः अस्ति। के सन्ति? सैनिकाः सन्ति। एकवचने सैनिक, बहुवचने सैनिकाः। वैद्यः अस्ति, वैद्याः सन्ति। एकवचने वैद्यः अस्ति, बहुवचने वैद्याः सन्ति। पाचकः अस्ति, एकवचने पाचकाः सन्ति। कः अस्ति? पाचकः अस्ति। के सन्ति? पाचकाः सन्ति। वृक्षः अस्ति। कः अस्ति? वृक्षः अस्ति। के सन्ति? वृक्षाः सन्ति। मित्राणि, अत्र ध्यानं ददातु। यदि एकवचने अपि वृक्षः विसर्गः आगच्छति, बहुवचने वृक्षाः, इदानीमपि विसर्गः आगच्छति। स्यूतः। कः अस्ति? स्यूतः अस्ति। के सन्ति? स्यूताः सन्ति। एकवचने कः, बहुवचने के। मित्राणि, अत्र ध्यानं भवन्तः ददतु। आरक्षकः, आरक्षका। किमस्ति? आरक्षकः, आरक्षकः। एकवचने आरक्षकः, बहुवचने आरक्षका। अत्रापि विसर्गः, अत्रापि विसर्गः। अर्चकः, एकवचने अर्चकाः। छात्रः, छात्राः। मार्गः, मार्गः। एकवचने मार्गः, बहुवचने मार्गः। आसन्दः, बहुवचने आसन्दाः। ग्रामः, एकवचने ग्रामः, बहुवचने। ये शब्दाः सन्ति मित्राणि, ते सर्वे शब्दाः किं? कः शब्दाः सन्ति? के शब्दाः सन्ति? ते सर्वे शब्दाः पुल्लिङ्गः शब्दाः सन्ति। मित्राणि, वयम् अग्रे चलामः। अत्र पश्यन्तु मित्राणि, शिक्षिका। का अस्ति? शिक्षिका अस्ति। काः सन्ति? शिक्षिकाः सन्ति। काः सन्ति? शिक्षिकाः सन्ति। एकवचने शिक्षिका, बहुवचने शिक्षिकाः। बालिका अस्ति। का अस्ति? बालिका अस्ति। का सन्ति? बालिकाः सन्ति। काः सन्ति? बालिकाः सन्ति। माला अस्ति। का अस्ति? माला अस्ति। का सन्ति? मालाः सन्ति। कपाटिका अस्ति। कपाटिकाः सन्ति। वेद्या। मित्राणि, अत्र ध्यानं ददातु। वेद्या, एकवचने, बहुवचने वेद्याः। आरक्षिका, एकवचने आरक्षिकाः, बहुवचने। महिला, एकवचने महिलाः, बहुवचने। स्थालिका, एकवचने स्थालिकाः, बहुवचने। पेटिका, एकवचने पेटिकाः, बहुवचने। शाटिका, एकवचने शाटिकाः, बहुवचने। मित्राणि, अत्र पश्यन्तु, ये शब्दाः सन्ति ते सर्वे शब्दाः स्त्रीलिङ्गः शब्दाः सन्ति। अत्र सर्वे शब्दाः एकवचने अस्ति। अत्र ये शब्दाः बहुवचने सन्ति। वयम् अग्रे चलामः मित्राणि। महिला, महिलाः। का अस्ति? महिला अस्ति। काः सन्ति? महिलाः सन्ति।
बालिका बालिकाः का अस्ति बालिका अस्ति का सन्ति बालिकाः सन्ति। एवमेव वयं वक्तुं शक्नुमः यदि शिशु अस्ति शिशवः सन्ति। एवमेव वयं वक्तुं शक्नुमः। वयम् अग्रे चलामः। नर्तिका एकवचने नर्तिकाः तपस्विनी तपस्विन्यः। एवमेव एकवचने बहुवचने वयं वक्तुं शक्नुमः। द्रोणी एकवचने द्रोण्यः बहुवचने। लेखनी लेखन्यः बहुवचने। अंकनी अंकन्यः। घटी घट्यः। नदी नद्यः। नगरी नगर्यः। कर्तरी कर्तर्यः। मित्राणि ये एकवचनमस्ति बहुवचनमस्ति। एकवचने बहुवचने एकवचने बहुवचने एकवचने बहुवचने एकवचने बहुवचने। बहुवचने सर्वदा विसर्गः आगच्छति एकवचने विसर्गः नास्ति इति अस्माभिः ध्यानं दातव्यम्। मित्राणि वयं किञ्चित् अग्रे चलामः। पुष्पं पुष्पाणि किमस्ति पुष्पमस्ति। कानि सन्ति पुष्पाणि सन्ति। किमस्ति कङ्कणमस्ति। कानि सन्ति कङ्कणानि सन्ति। फलम् अस्ति किमस्ति फलमस्ति। फलानि सन्ति। कानि सन्ति फलानि सन्ति। करवस्त्रमस्ति किमस्ति करवस्त्रमस्ति। कानि सन्ति करवस्त्राणि सन्ति। सः बालकः वः बालकः। दूरस्य कृते वयं प्रयोगं कुर्मः। सः बालकः। ते बालकाः ते के ते बालकाः। दूरस्य कृते बालकः एकवचन बालकाः बहुवचन। सः एकवचन ते बहुवचन इति अस्माभिः ध्यानं दातव्यम्। सः बालकः ते बालकाः। मित्राणि सः वैद्यः ते वैद्यः। सः आरक्षकः ते आरक्षकः। सः अर्चकः ते अर्चकः। सः छात्रः ते छात्रः। सः शिक्षकः ते शिक्षकः। ते भवन्तः अवगतवन्तः इति अहं चिन्तनं करोमि। मित्राणि वयं श्वः पठिष्यामः। धन्यवादः। नमो नमः।